ऋषिरुवाचा ओम त्रिकुणाता मसी देवी सात्वकीया त्रिधोदिता सा शर्वा चंडिका दुर्गा भद्रा भगवती जगते योग निद्रा हरे रुक्ता महाकाली तमो गुणा मधुकैटवनाशार्थम यातुष्का वाम्बुजासनः दशवक्त्रा दशभुजा दशपादाञ्जन प्रभा विशालया राजमाना त्रिंशल्लोचनमालया स्फुरद्दशन दंष्ट्रासा भीमरूपा विभूमिपा रूपसौभाग्यकान्तीनां सा प्रतिष्ठा महाश्रियः खड्गबाणगदाशूलचक्रशङ्खमुषुण्डिभृते परिघं कार्मुकं शीर्षं निश्योदरद्रुधिरं दधौ एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशीकुर्यात् पूजा कर्तुश्चराचरम् सर्वदेवशरीरेभ्यो याविर्भूतामित प्रभा त्रिगुणा सा महालक्ष्मी साक्षान्महिषमर्दिनी श्वेतानना नीलभुजा सुश्वेतस्तनमण्डला रक्तमध्या रक्तपादा नीलजम्भोरुन्मदा सुचित्तजगनादित्यबाल्याम्बरविभूषणा चित्रानुलेपना कान्तिरूपसौभाग्यशालिनी अष्टादशभुजा पूज्या सा सहस्रभुजा सती आयुधान्यत्र वक्ष्यन्ते दक्षिणाधक्करक्रमात् अक्षमालादकमलम् बाणोऽसि पुलिशम् ददा चक्रम् त्रिशूलम् परशुः शङ्खो घण्टा च पाशकः शक्तिर्दण्डश्चर्मचापम् पाणपात्रम् कमण्डलुः अलङ्कृतभुजा मेभिराजुधैः कमलासनाम् सर्वदेवमयी मीशाम् महालक्ष्मीमिमाम् नृप पूजयेत् सर्वलोकानाम् सदेवानाम् प्रभुर्भवेत् गौरीदेहात् समुद्भूता या सत्त्वैकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिबर्हिणी दधौ राष्ट्रभुजा बाणकुशलेशूलचक्रभृते शङ्खम् घण्टाम् नाङ्गलम् च कार्मुकम् वसुधाधिप एषा सम्पूजिता भक्त्या सर्वज्ञत्वम् प्रयच्छति निशुम्भमथिनी देवी शुम्भासुरनिबर्हिणी इत्युक्तानि स्वरूपाणि मूर्तीनाम् तव पार्थिव उपासनम् जगन्मातुः पृथगासाम् निशामय महालक्ष्मीर्यदा पूज्या महाकाली सरस्वती दक्षिणोत्तरयोः पूज्ये पृष्ठतो मिथुनद्वयम् विरिञ्चस्वरया मध्ये रुद्रो गौर्या च दक्षिणे वामे लक्ष्म्या ऋषिकेशः पुरतो देवतात्रयम् अष्टादशभुजा मध्ये वामे चास्यादशानना दक्षिणेऽष्टभुजा लक्ष्मीर्महतीति समर्चयेत् अष्टादशभुजा दैशा यदा पूज्या नराधिप दशानना चाष्टभुजा दक्षिणोत्तरयोस्तदा कालमृत्यू च सम्पूज्यो सर्वारिष्टप्रशान्तये यदा चाष्टभुजा पूज्या शुम्भासुरनिबर्हिणी नवास्या शक्तयः पूज्यास्तदा रुद्रविनायकौ नमो देव्या इति स्तोत्रैर्महालक्ष्मीम् समर्चयेत् अवतारत्रयार्चायाम् स्तोत्रमन्त्रास्तदाश्रयाः अष्टादशभुजा चैषा पूज्या महिषवर्धिनी महालक्ष्मीर्महाकाली सैव प्रोक्ता सरस्वती ईश्वरी पुण्यपापानाम् सर्वलोकमहेश्वरी महिषान्तकरी येन पूजिता सा जगत्प्रभुः पूजयेज्जगताम् धात्रीम् चण्डिकाम् भक्तवत्सलाम् अर्घ्यादिभिरलङ्कारैर्गन्धपुष्पैस्तथाक्षतैः भूमैर्दीपैश्च नैवेद्यैर्नानाभक्ष्यसमन्वितैः रुधिराक्तेन बलिना मांसेन सुरया नृप बलिमांसादिपूजेयम् विप्रवद्यामयेदिता तेषाम् किल सुरा मांसैर्नोक्ता पूजा नृप क्वचित् प्रणामाचमनीयेन चन्दनेन सुगन्धिना सकर्पूरैश्च ताम्बूलैर्भक्तिभावसमन्वितैः वामभागे क्रतो देव्याश्चिन्नशीर्षम् महासुरम् पूजयेन्महिषम् येन प्राप्तम् सायुज्यमीशया दक्षिणे पुरतः सिंहम् समग्रम् धर्ममीश्वरम् वाहनम् पूजयेद्देव्या धृतम् येन चराचरम् कुर्याच्च स्तवनम् धीमांस्तस्य एकाग्रमानसः ततः कृताञ्जलिर्भूत्वा स्त्वीतचरितैरिमैः एकेन वा मध्यमेन नैकेनेतरयोरिह चरितार्थम् तु न जपेज्जपच्छिद्रमवाप्नुयात् प्रदक्षिणा नमस्कारान् कृत्वा मूर्तिराञ्जलिः
क्षमापये जगद्धात्री मुहुर्मुहुरतन्द्रितः प्रतिश्लोकम् च जुहुयात् पायसम् तिरसर्पिषा जुहुयात् स्तोत्रमन्त्रैर्वाचण्डिकायै शुभम् हविः भूयो नाम पदैर्देवीम् पूजयेत् सुसमाहितः प्रयतः प्राञ्जलिः प्रह्वः प्रणम्यारोप्यदात्मनि सुचिरम् भावयेदीशाम् चण्डिकाम् तन्मयो भवेत् एवम् यः पूजयेत् भक्त्या प्रत्यहम् परमेश्वरीम् भुक्त्वा भोगान् यथा कामम् देवी सायुज्यमाप्नुयात् यो न पूजयते नित्यम् चण्डिकाम् भक्तवत्सलाम् भस्मीकृत्यास्य पुण्यानि निर्दहेत् परमेश्वरी तस्मात् पूजय भूपाल सर्वलोकमहेश्वरी यथोक्तेन विधानेन चण्डिकाम् सुखमाप्स्यसि।